श्रीमद् वाल्मीकि रामायणं सुंदरकांडं दशमः सर्गः हनुमान पुष्पक विमाने नानालंकरणोपशोभितोपकरण भासुर शयनोत्तमशायिनं बहुविधाभरणा वेभूषित वपुषं रावणं ददश तदविदुरतः पनव मृदंग वेणु वीणा ढक्कादीना नाथोच्चालिंगित वपुषां सुप्त्यनवस्तांग प्रत्यंगानां शैलूषीनां मध्ये अद्भुत शयन शायिनीं उज्ज्वाल भरणोपशोभितां मंदोदरीं दृष्ट्वा सेयं सीतेति मत्वा संजातः शः पुच्छ चुंबनादि कायेय आविश्चकार तत्र दिव्योपमं मुख्यं स्फाटिकं रत्नभूषितं अवेक्षमानो हनुमान् ददर्श शयनासनम् दान्तकाञ्चन चित्राङ्गै वैदूर्यैश्च वरासनैः महार्हास्तरणोत्पेतैर् उपपन्नं महाधनैः तस्य चैकतमे देशे दिव्यमालोपशोभितं ददर्श पाण्डुरं छत्रं ताराधिपतिसन्निभं जातरूपपरिक्षिप्तं चित्रभानुसमप्रभम् अशोकमाला विततं ददर्श परमासनं वालव्य जनहस्ताभिर्वीज्यमानम् समन्ततः गन्धैश्च विविधैर्जुष्टं वरधूपेन दूपितं परमास्तरणास्तीर्णा मातीर्णम् अविकाजिन संवृतम् तामभिर्वरमाल्यानां समन्तादुपशोभितं तस्मिन् जीमूतसङ्काशं प्रदीप्तोज्ज्वल कुण्डलं लोहिताक्षं महाबाहुं महारजतवाससं लोहितेनानुलिप्ताङ्गं चन्दनेन सुगन्धिना सन्ध्यारक्तमिवाकाशे तोयदं सतङ्गिगुणं वृत्तमाभरणै दिव्यैः सरुषं सुरूपं कामरूपिणं सवृक्षवनगुल्माढ्यं प्रसुप्तमिव मन्दरं क्रीडत्वोपरतं रात्रौ वराभरणभूषितं प्रियं राक्षसकन्यानां राक्षसानां सुखावहम् अप्युपरतं वाचापि ददर्श स महाकपिः भास्वरे शयने वीरं प्रसुप्तं राक्षसाधिपं निःश्वसन्तं यथा नागं रावणं वानरोत्तमः आसाद्य परमोद्विग्नः सोपासर्पत् सुभीतवत् अतारोहण मासाद्य वेदिकांतरमाश्रितः क्षीभं राक्षसार्दूलं प्रेक्षते स्म महाकपिः शुशुभे राक्षसेन्द्रस्य स्वपतशयनं शुभं गन्धहस्तीनि संविष्टं यथा प्रस्रवणं महत् काञ्चनाङ्गदसंनद्धो ददर्श स महात्मनः विक्षिप्तौ राक्षसेन्द्रस्य भुजाविन्द्रध्वजोपमौ ऐरावतविषानाग्रैरापीडन कृतव्रणौ वज्रोल्लिखितपीनांसौ विष्णुचक्रपरीक्षतौ पीनौ समसुजातांसौ संगतौ बलसंयुतौ सुलक्षणनखागुष्टौ स्वंगुलीयकलक्षितौ संवृत्तौ परिगाकारौ वृत्तौ करिकरोपमौ विक्षिप्तौ शयने शुभ्रे पञ्चशीर्ष
शीशा विवोरणै वोरणौ शशक शशक क्षतजकल्पेन सुशीतेन सुगन्धिना चन्दनेन परार्ध्येन स्वनुलिप्तौ स्वलङ्कृतौ उत्तम स्त्री विमृदितौ गन्धोत्तमनिषेवितौ यक्षपन्न गन्धर्व देवदानवराविनौ ददर्श स कपिस्तस्य बाहुशयन संस्थितौ मन्दरस्यान्तरे सुप्तौ महागी ऋषिताविव ताभ्यां सपरिपूर्णाभ्याम् उभाभ्यां राक्षसेश्वरः शुशुभे छलसङ्काशः शृङ्गाभ्यामिव मन्दरः चूतपुन्नागसुराभिर् बकुलोत्तम संयुतः मृष्टा नरस संयुक्तः पानगन्धः पुरस्सरः तस्य राक्षसराजस्य निश्चकार निश्चक्राम महामुखात् शयानस्य विनिश्वासः पूरयन्निव तद्गृहम् मुक्ता मणिविचित्रेण काञ्चनेन विराजता मुकुटेनापवृत्तेन कुण्डलोज्ज्वलितना ज्वलिताननम् रक्तचन्दन दिग्धेन तथाहारेण शोभिना पीनायत मिशालेन वक्षसाभि विराजता पाण्डुरेणापविद्धेन क्षौमेन क्षतजेक्षणम् महार्येण सुसंवीतम् पीतिनोत्तरवाससा माषराशि प्रतीकाशम् निःश्वसन्तम् भुजङ्गवत् गाङ्गे महति तोयन्ते प्रसुप्तमिव कुञ्जरम् चतुर्भिः काञ्चनैर्दीपैः दीप्यमानं चतुर्दिशं प्रकाशीकृत सर्वांगं मेघं विद्युत् गुणैरिव पादमूलागतश्चापि ददर्श सुमहात्मनः पत्नी स प्रियभार्यस्य तस्य रक्षः पते गृहे शशिप्रकाशवदना वरकुण्डलभूषणाः अम्लानमाल्याभरणा ददर्श हरियूतपः नृत्यवादित्रकुशला राक्षसेन्द्रुभुजाङ्गाः वराभरणधारिण्यो निषण्णाददृशे कपिः वज्रवैदूर्यगर्भाणि श्रमणान्तेषु योषितां ददर्शतापनीयानि कुण्डलान्य अङ्गदानि च तासां चन्द्रोपसै सौम्यैर्वक्त्रैः शुभैर्ललितकुण्डलैः विराजत विमानं तन् तन्नभस्तारागणैरिव मदव्याया मखिन्नास्ता राक्षसेन्द्रस्य योषितः तेष्वकाशेषु प्रसुप्तास्तनुपमध्यमाः अङ्गहारैस्ततैर्वा तथैवान्या कोमलैर्नृत्यशालिनी नित्यस्तशुभ सर्वाङ्गी प्रसुप्तावरवर्णिनी काचिद्वीनां परिष्वज्य प्रसुप्ता सम्प्रकाशते महानदी प्रकीर्णेव नलिनी पोतमाश्रिता अन्या कक्षगतेनैव मङ्गुकेनासिते क्षणा प्रसुप्ता भामिनी भाति बालपुत्रेव वत्सला पटहं चारु सर्वाङ्गी न्यस्य शेते शुभस्तनी चिरस्य रमणं लब्ध्वा परिष्वज्येव कामिनी काचिद्वीनां परिष्वज्य क्षुप्ता कमललोचना वरं प्रियतमं गृह्य सकामेव हि कामिनी विपञ्चीं परिगृह्यात्न आन्या नियता नृत्यशालिनी निद्रावशमनुप्राप्ता सहकान्तेव भामिनी अन्या कनकसङ्काशैर् मृदुपीनैर्मिन् मनोरमैः मृदङ्गं परिविद्याङ्गैः प्रसुप्ता
मत्तलोचना भुजपाशान्तरस्य तेन कक्षगेन कृशोदरी पनावेन सहा निन्द्या सुप्ता मदकृतश्रमा डिण्डिमं परिगृह्यान्या तथैवासक्त डिण्डिमां प्रसुप्ता दरुणं वत्सम् उपगुह्येव भामिनी काचिदाडम्बरं नारी भुजसंभोगपीडितं कृत्वा कमलपत्राक्षी प्रसुप्ता मदमोहिता कलशीम पविद्यान्मा पविद्यान्या प्रसुप्ता भाति भामिनी वसन्ते पुष्पशवला मालेव परिमार्जिता पाणिभ्यां च कुचौ काचित् सुवर्णकलशोपमा उपगुह्याम्बला सुप्ता निद्रावलस्मुपागता अन्या कमलपत्राक्षी पूर्णेन्दुसदृशानना अन्या मालिङ्ग्यसुश्रोणीं निद्रावशमुपागता अतो ध्यानी विचित्राणि परिष्वज्य वरास्त्रियः निपीड्य चक्कुचैः सुप्ता कामिन्यः कामुकानिव तासामेकांत विन्यस्ते शयानां शयने शुभे ददश रूपसंपन्ना मततां सकपिस्त्रियं मुक्ता मनिसमायुक्तैर् भूषणै सुविभूषितां विभूषयन्तीमिव च स्वश्रिया भवनोत्तमं गौरीं कनकवर्णाभां इष्टामन्तः परेश्वरीं कपिर्मन्दोदरीं तत्र शयानां चारुरूपिणीं सतां दृष्ट्वा महाबाहुः भूषिता मारुतात्मजः तर्कयामास सीतेति रूपयौवनसम्पदा हर्षेण महता युक्तो ननन्दहर्युतपः दृष्ट्वा सीतेति तत्राभूत् दीनश्चारित्रदर्शनात् अस्फोटयामास चुचुम्बपुच्छं ननन्दचिक्रीडजगौ जगाम स्तम्भानरोहन् निपपातभूमौ निदर्शयन् स्वं प्रकृतिं कपीनाम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे दशमः सर्गः